द्वे संस्कृत आयोगस्य प्रतिवेदनस्य मूलभावः। एकं माध्यमिकविद्यालयेषु अनिवार्य संस्कृतशिक्षा। द्वे त्रिभाषासूत्रस्य स्थाने भाषासूत्रं मातृभाषा आङ्ग्लभाषा संस्कृतम्। त्रीणि पारम्परिकशास्त्रसंरक्षणार्थं संस्कृतविश्वविद्यालयः, संस्कृतपरिषदः, संस्कृतसंस्थानं, विद्यापीठः इत्यादीनां विकासः। चत्वारि आधुनिकपरम्परागतप्रणाल्योरेकीकरणम्। पञ्च संस्कृतेभ्यः भारतीयभाषाभ्यः तदन्यसम्बद्धविषयेभ्यः पाठ्यक्रमे समरूपेण स्थानं प्रदेयम्। षट् संस्कृतशिक्षणार्थं विशेषविधयः अन्वेषणीयः। सप्त संस्कृतशिक्षणस्य कौशलात्मकविकासः। अष्ट संस्कृतशोधकार्यम्। नव संस्कृतपाण्डुलिपीनां सङ्ग्रहणं प्रकाशनञ्च। संस्कृतं जनप्रियकर्तुं परामर्शः। एकं व्यक्तिगतकक्षाणामायोजनम्। द्वे अध्ययनसमूहानां निर्माणम्। त्रीणि व्यक्तिगतपरीक्षाव्यवस्था। चत्वारि संस्कृतशिक्षणविधीनां सरलीकरणम्। पञ्च संस्कृतसङ्घसम्मेलनसभादीनाम् आयोजनम्। षट् संस्कृते वादविवादः। सप्त संस्कृतसाहित्यस्य सङ्गीतात्मकपाठः। अन्ते आयोगस्य कथनमस्ति यत् केन्द्रीयप्रादेशिकसर्वकाराभ्यां तेषां प्रतिवेदने ध्यानं प्रदेयम्, यतो हि प्रतिवेदने प्रदत्ता प्रत्येकं संस्तुतिः संस्कृतस्य कस्यापि भागस्य समुन्नयनाय विद्यते। ख संस्कृतपाठ्यक्रमः। सर्वाणि पाठ्यक्रमः एकः मार्गः यो छात्रेषु स्वदेश्यानां प्राप्त्यर्थम् आवश्यकमस्ति। पाठ्यक्रमस्य अर्थः लेटिन् भाषायाः कुरेरी शब्दात् अभवत्, यस्य अर्थः अस्ति लक्ष्यं प्रति गमनस्य धावनमार्गम्। एते विद्यालयनियन्त्रणे स्थितस्य शिक्षार्थिनः समस्तानुभवाः पाठ्यक्रमान्तर्गताः भवन्ति हि। विभिन्नाध्ययनसङ्घटितक्रिया पाठ्यक्रमेतरक्रिया विद्यालयीय सामाजिकजीवन विद्यालयीय वातावरणादीनि पाठ्यक्रमे स्वस्वस्थानं लभन्ते। छात्राणां सर्वाङ्गीणविकासाय विद्यालयस्य सम्पूर्णजीवनमेव पाठ्यक्रमो भवति। यः छात्राणां जीवनस्य सर्वान् पक्षान् प्रभावयति तेषां सन्तुलितविकासे साहाय्यं भवति। पाठ्यक्रमे संस्कृतभाषायाः स्थानं कीदृशं भवेत्? इदं चिन्तनम् आवश्यकम् अस्ति यत् संस्कृतं न केवलमेका भाषा एव वर्तते, अपितु संस्कृतं तु भारतीयपरम्परा सभ्यतयोश्च प्रतीकमस्ति। अतः देशस्य सर्वेषु विद्यालयेषु महाविद्यालयेषु च संस्कृतशिक्षायाः समुचिता व्यवस्था स्यात्। संस्कृतपाठ्यक्रमस्य प्रकाराः। संस्कृताध्ययनस्य दृष्ट्या भारतवर्षे प्रायशः द्वयोः पाठ्यक्रमयोः व्यवस्था अस्ति। एकं शास्त्रीयविद्यालय महाविद्यालयेषु च। प्रथमा प्रवेशिका, मध्यमा उपाध्यायः, शास्त्री, स्नातकः, प्रविधिः पाठ्यक्रमः यः साहित्ये व्याकरणे दर्शने आयुर्वेदे ज्योतिषे धर्मशास्त्रे आचार्यः इति उपाधिं प्रददाति तान् पाठ्यक्रमे अवश्यः सम्मिलितः भवेत्। विशिष्टदक्षताप्राप्त्यर्थं प्रवीणताप्राप्त्यर्थं च अनुसन्धानकार्येषु विशेषावधानस्य आवश्यकता अस्ति। विद्यावारिधि PhD इति विद्यावाचस्पते D.Litt इत्यादि उपाधीनां प्राप्त्यर्थं छात्रेभ्यः आर्थिकसहायता उपलब्धं भवेत्। द्वे आधुनिकविद्यालय महाविद्यालयेषु च षष्ठकक्षातः संस्कृतस्याध्ययनं मातृभाषायां क्षेत्रीयभाषायां च भवति। पाठ्यक्रमनिर्माणस्य प्रमुखसिद्धान्ताः। एकं बालकेन्द्रीयतायाः सिद्धान्तः। पाठ्यक्रमनिर्माणस्य अयं महत्त्वपूर्णः सिद्धान्तः वर्तते। अस्मिन् सिद्धान्ते बालकानां रुचीनाम् आवश्यकतानां मनोवृत्तीनां क्षमतानां योग्यतानाम् अधिकं महत्त्वं वर्तते। राष्ट्रीयशिक्षानीति 1986 अनुसारं बालकेन्द्रित पाठ्यक्रमस्य संस्तुतिः कृतम्। द्वे रचनात्मकशक्तेः उपयोगितायाः सिद्धान्तः। पाठ्यक्रमे साहित्य ललितकला शिल्प विज्ञान इत्यादिविषयां पाठ्यक्रमे महत्त्वपूर्णस्थानं दातव्यम्। छात्रेषु सृजनात्मकशक्तेः वर्धनार्थं व्यावसायिकविषयाणां प्रायोगिकविषयाणां च सम्मिलितं करणीयम्। त्रीणि उपयोगितायाः सिद्धान्तः। पाठ्यक्रमनिर्माणस्य निर्माणं वर्तमानजीवने भाविजीवने च जीवनोपयोगी विषयाणां क्रियाणां च आधारे कर्तव्यम्। चत्वारि परिवर्तनशीलतायाः सिद्धान्तः। पाठ्यक्रमः परिवर्तनशीलः भवितव्यम्। पाठ्यक्रमः प्रत्येकं वातावरणस्य अनुकूलं भवेत्। विषयाध्यापकः अपि अध्यापनसमये प्रकरणे स्थानीयोदाहरणानि दातुं शक्नोति। पञ्च विविधतायाः सिद्धान्तः। एकस्याम् एव कक्षायां विभिन्नयोग्यता अभिवृद्धि अभिरुचियुक्ताः छात्राः भवन्ति। पाठ्यक्रमे सर्वस्तरीयछात्राणाम् अनुरूपं विषयेषु क्रियासु च विविधता अपि भवितव्यम्। षट् सहसम्बन्धस्य सिद्धान्तः। पाठ्यक्रमे निर्धारिताः विषयाः परस्परः सहसम्बन्धिता भवितव्याः। विषयेषु सह सम्बन्धेन बालकज्ञानस्य समग्ररूपेण परिचितः भवति। सप्त क्रीडाविधिः सिद्धान्तः।
क्रीडाविधिद्वारा अधिगमः आनन्ददायी स्थायी च भवति। एतासु क्रीडाविधिषु माण्टेसरी, किण्डर्गार्टन्, प्रोजेक्ट् इति प्रमुखाः सन्ति। पाठ्यक्रमनिर्माणे क्रीडाक्रियासु अधिगमक्रियासु च समन्वयं स्थापितव्यम्। 8 वैयक्तिकानुरूपतायाः सिद्धान्तः। पाठ्यक्रमः बालकस्य वैयक्तिक आवश्यकतानाम् अनुरूपं भवितव्यम्। पाठ्यक्रमः बालकस्य आयु अनुरूपं, मानसिक विकासानुरूपं च अपि भवेत्। 9 सामाजिकानुरूपतायाः सिद्धान्तः। पाठ्यक्रमः बालकस्य सामाजिकावश्यकतानाम् अनुरूपम् अपि भवितव्यम्। पाठ्यक्रमः छात्रेषु राष्ट्रीयतां, धर्मनिरपेक्षतां, जनतन्त्रतात्मकदृष्टिकोणम् उत्पन्नकरणे सहायकः भवेत्। 1 अनुभवानां पूर्णतायाः सिद्धान्तः। पाठ्यक्रमस्य अन्तर्गते मानवजातेः अनुभवानां सम्पूर्णतया निहितः भवति। पाठ्यक्रमे सैद्धान्तिकविषयैः सह मानवस्य अनुभवानाम् अपि उचितं स्थानं भवेत्। यान् छात्रः क्रीडाक्षेत्रे, कक्षाकक्षे, पुस्तकालये, प्रयोगशालायां, शिक्षकानां सम्पर्केण प्राप्नोति। अतः पाठ्यक्रमे अनुभवानां सम्पूर्णता अपि आवश्यकी वर्तते। संस्कृतपाठ्यक्रमस्य रचनासमये धातव्याः बिन्दवः। 1 पाठ्यक्रमः पूर्वकक्षास्तरतः आगामिस्तरस्य भवेत्। 2 छात्राणां स्तरस्य रुचेर्वा पूर्णरूपेण स्थानं स्यात्। 3 पाठ्यक्रमः स्वतः पूर्णः भवेत्, यथा उच्चारणं, वाचनं, शब्दावली, रचनाकार्य, अनुवादं, भाषातत्त्वं, शब्दरूपं, धातुरूपम् इत्यादीनां स्पष्टः उल्लेखः भवेत्। 4 पाठ्यक्रमे कथा, कविता, संवादः, गद्यं, पद्यं, रचना, एकाङ्की भवेयुः। 5 पाठ्यक्रमे सामाजिक, नैतिक, सांस्कृतिक, आध्यात्मिक वातावरणेन सह सम्बन्धिः यथार्थवादे च आधारितः भवेत्। 6 माध्यमिक, उच्चमाध्यमिक स्तरयोः मातृभाषायाः संस्कृतस्य च समन्वितः निर्धारयितुं शक्यते। 7 राष्ट्रीयशिक्षानीतीनां निर्धारणसमये संस्कृतं प्रति विशिष्टं ध्यानं देयम्। त्रिभाषासूत्रम्। त्रिभाषासूत्रान्तर्गते विद्यालयेषु 3 भाषाणां शिक्षणम् अनिवार्य स्वीकृतम्। 3 भाषासु मातृभाषा अथवा क्षेत्रीयभाषा 2 हिन्दी, 3 आङ्ग्लभाषा च सन्ति। सर्वैः राज्यैः इमं सिद्धान्तं स्वीकृतं। च माध्यमिकस्तरेषु संस्कृत पाठ्यक्रमं, पाठ्यपुस्तकानि च। 6 अद्यतनशिक्षाप्रणाल्यां पाठ्यपुस्तकस्य स्थानमत्यन्तं महत्त्वपूर्णं वर्तते। शिक्षणस्य केन्द्रबिन्दुरस्ति पाठ्यपुस्तकम्। पाठ्यपुस्तकस्य मुख्योद्देश्यानि वाचनं, लेखनं, व्याकरणशिक्षणं, गहनाध्ययनं च भवन्ति। एतदतिरिक्ततया द्रुतपाठपुस्तकान्यपि पाठ्यक्रमे निर्धारितानि भवन्ति। एतेषामुद्देश्यं विस्तृताध्ययनं भवति। भाषाशिक्षणे पाठ्यपुस्तकानाम् अवलम्बनम् आवश्यकं भवति, यतः छात्राणां विषयवस्तुना साकं भाषायाः स्वरूपमपि बोधनीयं भवति। शैक्षणिकस्तरे सर्वत्र समरूपतां सम्पादयितुं च पाठ्यपुस्तकस्य प्रयोगो आवश्यकः। पाठ्यपुस्तकं पाठ्यविषयाणां, व्याकरणस्य च अध्ययनेन, अभ्यासैश्च अर्जितस्य ज्ञानस्य स्थायित्वं विधातुं प्रमुखं साधनं भवति। पाठ्यपुस्तकं वर्तमानशिक्षायाः आधारशिला वर्तते। पाठ्यपुस्तकानाम् आवश्यकता। 1 पाठ्यपुस्तकानां प्रयोगेण पाठानां पठने च सहायता भवति। 2 अधीतानां पाठानां स्मरणाय प्रबलं साधनं भवति। 3 ज्ञानोपार्जनाय पाठ्यपुस्तकस्य साहाय्यमपेक्षितं भवति। 4 छात्राणां गृहकार्यकरणे सौविध्यं भवति। 5 पाठ्यपुस्तकं भाषाशिक्षणस्य साधनं भवति, न तु साध्यम्। 6 भाषाशिक्षणस्य विशिष्टोद्देश्यानां प्राप्तौ सहायकं भवति। पाठ्यपुस्तकस्य उद्देश्यानि। 1 बालकानां ज्ञानस्य सीमायाः विस्तारः। 2 व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणा। 3 छात्राणां कल्पनाशक्तेः विकासः। 4 विविधविषयाणां, विभिन्नशैलीनां च परिचयः। 5 छात्रेषु स्वाध्यायं प्रति रुच्युत्पादनम्। 6 संस्कृतपाठ्यपुस्तकस्य मुख्योद्देश्यं तावत् सांस्कृतिकलक्ष्याणां पूरणम्। संस्कृतपाठ्यपुस्तकानां प्रकाराः। 1 सूक्ष्माध्ययनस्य पुस्तकानि। सूक्ष्माध्ययनस्य पुस्तकानामध्ययनं गम्भीररूपेण भवति। एतेषामुद्देश्यं बालकानां शब्दभण्डारस्य वर्धनं, भाषाज्ञानस्य वर्धनं, सूक्तीनां, लोकोक्तीनां च परिचयः, विभिन्नप्रसङ्गानां स्पष्टज्ञानं च भवति। एतेषामध्ययनेन बालकानां ज्ञानं वर्धते। लेखकानां, कवीनां च विचाराः ज्ञायन्ते, यथा गद्य, पद्य, व्याकरण, अनुवादादि सम्बद्धानि पुस्तकानि। 2 विस्तृताध्ययनस्य पुस्तकानि। विस्तृताध्ययनस्य पाठ्यपुस्तकानां प्रयोगः द्रुतपाठस्य कृते भवति। अत्र सरलभाषायाः प्रयोगो भवति।
एतेपामुद्देश्यं छात्राणां शीघ्रवाचनस्याभ्यासो भवते। 6. माध्यमिकस्तरेषु आदर्शपाठ्यपुस्तकस्य विकासः तेषां बाह्य आन्तरिकगुणानि च। 7. पाठ्यपुस्तकनिर्माणस्य सिद्धान्ताः सत्पाठपुस्तकस्य केचन विशिष्टताः भवन्ति। एते विशेषाः पाठ्यपुस्तकनिर्माणे सहायकाः भवन्ति। तेषां पक्षद्वयं दृश्यते। क आन्तरिकपक्षः, ख बाह्यपक्ष इति। घ आन्तरिकपक्षस्य सिद्धान्ताः। 1. स्वोद्देश्यता प्रत्येकं पाठ्यपुस्तकं कैश्चित् निश्चितैः उद्देश्यैः निर्मीयते। तेषामुद्देश्यानां सम्पादनं तत्र स्यात्। 2. स्तरानुगुणता पाठ्यपुस्तके सञ्चिता सामग्री छात्राणां शारीरिक-मानसिकस्तरानुगुणं भवेत्। किशोरावस्थायां छात्राः कथावर्णने, प्रकृतिवर्णने, यात्रावर्णने, जीवितचरित्रेषु च आसक्ताः भवन्ति। अतः तादृशविषयाः तेषां पाठ्यपुस्तके भवेयुः। 3. व्यावहारिकता पाठ्यविषयाः छात्राणां परिसरेण, जीवनेन च सम्बद्धाः स्युः। 4. रोचकता पाठ्यसामग्री बालानां रुच्यनुसारं भवेत्। उच्चस्तरे सामाजिकाः, वैज्ञानिकाश्च विषयाः स्युः। हास्यकथाः बालानां नोविनोदाय भवेयुः। 5. विषयवैविध्यं पाठ्यपुस्तके विषयाणां वैविध्यं सम्पादनीयम्। गद्यं, पद्यं, नाटकं, निबन्धाः, सम्भाषणम् इत्यादि साहित्यप्रकाराः भवेयुः। 6. आदर्शवादः बालकानां जीवने उन्नतादर्शिनां नैतिकतायाश्च उत्पादनाय अनुकूलाः विषयाः भवेयुः। 7. आधुनिकविषयाणां समावेशः आधुनिककाले नवीनविषयेषु संस्कृतस्य उपयोगं ज्ञापयितुम् आधुनिकविषयाणामपि समावेशः आवश्यकः। वैज्ञानिकाविष्काराः, प्रजातन्त्रं, पञ्चायतनं, नगरपालिका, नेतॄणां जीवनचरित्राणि च पाठ्यपुस्तके समावेशेयुः। 8. उपयुक्तता पाठ्यपुस्तके समाविष्टयः विषयाः छात्राणां दैनिकव्यवहारे, जीवने च उपयुक्ताः स्युः। 9. व्यवस्थितक्रमः पाठ्यपुस्तकस्य सामग्री व्यवस्थिता स्यात्। पाठ्यपुस्तके ऋतुभिः, उत्सवैश्च सम्बद्धाः पाठाः तत्तत्समये पाठिताः भवेयुः। 1.0. अभ्यासः पाठ्यपुस्तके प्रत्येकं पाठस्य अन्ते अभ्यासकार्यम् अवश्यं दातव्यम्। यथा शब्दार्थः, वाक्यप्रयोगः, व्याकरणकार्यं, रिक्तस्थानानां पूरणं, गद्यांशानां, पद्यांशानां च व्याख्या, अनुवादः, अन्यप्रश्नाः अभ्यासार्थं स्युः। 1.1. भाषाधिकारवर्धनं पाठ्यपुस्तकस्य भाषा बालानां योग्यतानुसारं स्यात्। शब्दानां चयनं, वाक्यानां योजना, सूक्तीनां सङ्ग्रहश्च बालानां भाषाधिकारं वर्धयन्ति। न बाह्यपक्षस्य सिद्धान्ताः। 1. आकारः पाठ्यपुस्तकानामाकारः आवश्यकतानुसारं अल्पो वा अधिको वा स्यात्। 2. सम्पादनं प्राथमिकस्तरे, माध्यमिकस्तरे, उच्चस्तरे च संस्कृतशिक्षणाय प्रायः संस्कृतसङ्ग्रहाणां प्रयोगः क्रियते। अतः एतेषां सम्पादनं सश्रद्धं कर्तव्यम्। 3. चित्राणि विषयाणां स्पष्टीकरणे सहायकानि भवन्ति। पाठ्यपुस्तकानामुपयोगस्य वर्धनाय चित्राणि भवेयुः। 4. मुद्रणं पाठ्यपुस्तकस्य मुद्रणं शुद्धं स्यात्। शीर्षकाणां कृते भिन्नप्रकाराणि मुद्राक्षराणि उपयुज्येरन्। पदानां वाक्यानां च मध्ये उचितं व्यवधानं स्यात्। 5. नाम पाठ्यपुस्तकस्य बाह्यगुणेषु प्रभावो वर्तते। पाठ्यपुस्तकस्य नाम सरलं, संक्षिप्तं, स्पष्टं, आकर्षकञ्च भवेत्। 6. आवरणं पुस्तकस्य बन्धनं सुदृढं, बाह्यावरणमाकर्षकञ्च स्यात्। मुखपुटे रागरञ्जितानि चित्राणि छात्राणां प्रसादकानि स्युः। उच्चस्तरे कलात्मकानि चित्राणि भवेयुः। 7. मूल्यं पाठ्यपुस्तकस्य मूल्यमुचितं स्यात्। संस्कृतपाठ्यपुस्तकस्य प्रयोगे संस्कृताध्यापकाः संस्कृतशिक्षणे मार्गदर्शकरूपेण कार्यं कुर्वन्तु। पाठ्यपुस्तकस्य दिशानिर्देशानुसारं बालकान् संस्कृतं पाठयन्तु। पाठ्यपुस्तकं पठितुं छात्रान् प्रेरयेयुः।